वृषभानुसुते देवी प्रणमामि हरि प्रिये वाञ्छाकल्पितरुभ्यश्च कृपा सिन्धुभ्यैव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। श्रीमद्भगवद्गीता प्रथम अध्याय। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः माम काः पाण्डवाश्चैव किं कुर्वत संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकम् योधं दुर्योधनस्तदा आचार्यम् उपसंगम्य राजा वचनम् अब्रवी पश्येताम् पाण्डुपुत्राणाम् आचार्ये महतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र सूरामहेश्वासा भीमार्जुन समायुधि युयुधानु विराटश्च द्रुपदश्च महारथा धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् गुरुजेत् कुन्तिभोजश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथा अस्माकं तु विशिष्टाये तान्यबोधद्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमिते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौम्यदत्तेस्तथैव च अन्ये च बावाशूरा मदर्थे त्यक्तजीविता नानाशस्त्रप्रहरणा सर्वे युद्ध विशारदा अस्माकम् अपर्याप्तम् तदस्माकम् बलम् भीष्माभिरक्षितम् पर्याप्तम् तदमेतेषाम् बलम् भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागम् अवस्थिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षम् गुरुवृद्धा पितामह सिंहनादं विनद्योच्य शङ्खं दद्मो प्रतापवा तथा शङ्खाश्च भैर्यश्च
प्रणवानक गो मुखा सेवाभ्यन्यंत सशब्द स्तुम लो भव तथा श्वेतर्युक्त महति सिंदने स्थित माधव पांडवश्च दिव्यो शंखो प्रदमतु पांचजन्यम ऋषिकेशो देवदत्तम धनंजय पुंड्रम दद्मो महाशंख भीमकर्मावृकोदर अनंत विजयम राजा कुंती पुत्रो युधिष्ठिरः नकुलः स्तः देवश्च सुघोष मणिपुष्पक काश्यश्च परमेश्वासः शिखंडी च महारथ दृष्टद्युम्नो विराटश्च सात्विकश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथ्वीपते सौभद्रश्च महाबाहो शंखान् दद्मो पृथक् पृथक् सघोषो धार्तराष्ट्रण हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमलोभ्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्र संपाते धनुरोद्यम पांडवः ऋषिकेशं तदा वाक्यं इदम् आह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथम स्थापय मे च्युत यावदेतान् निरीक्षेह योद्धुकामानवस्थितान् गैर्मया सा योद्धव्यम् अस्मिन् रणसमुद्यमे युत्स्यमानानवेक्षेह य एतेऽत्र समागता धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रिय चिकीर्षवः संजय उवाच एवमुक्तो ऋषिकेशो मुदाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तम भीष्म द्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतां समवेतान् कुरुनिति तत्र पश्यन् स्थितान् पार्थ पितृनथ पितामह आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीन् तथा ससुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया पर्याविष्टो विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितां सीदन्ति मम गात्राणि
मुखं च परिशुष्यति वेपथश्च शरीरे मे रोमहर्षश्च जायते गांडीवं स्रंसते हस्तात् त्वच्च वैपरिदह्यते न चाशक्नोम्यवस्थातुम् भ्रमति वै च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न चाश्रेयोनु पश्यामि हत्वा स्वजनम् आहवे न कांक्षे विजयं कृष्ण न चाराज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे कांक्षितं नो राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च आचार्या पितरः पुत्राः तथैव च पितामहा मातुला ससुरा पौत्रा श्याला सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपित्रैलोक्यराजस्य हेतो किं नु महि कृते निहत्य धार्तराष्ट्रान्नः का प्रीति स्याञ्जनार्दन पापमेवाश्रयेदस्मा हत्येतानाततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स बान्धवा स्वजनं हि कथं हत्वा सुखिनः श्याम्य माधव यद्यप्येते न पश्यन्ति लोभोपहत चेतसः कुलक्षय कृतं दोषम् मित्रद्रोहे च पातक कथं न गेयम् अस्माभिः पापादस्मान् निवर्तितो कुलक्षय कृतं दोषम् कृपश्यन् भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातना धर्मे नष्टे कुलं कृत्नम् अधर्मो भवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्री सुदुष्टा सुवार्ष्णेय जायते वर्णशङ्करः शङ्करो नरकाय कुलग्नानां कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रिया दोषैरेत कुलग्नानां वर्णशङ्करकारक उत्साद्यन्ते जातिधर्मा कुलधर्माश शाश्वता उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुसुश्रुम अहो बत महत्पापं कर्तुं व्यवसिता वयम् यद्राज्य सुखलोभेन हन्तुं स्वजनं मुद्यता संजय उवाच
एव मुक्त्वा अर्जुन शंखे छूट गया यदि माम प्रतिकार अशस्त्रम शस्त्र पाणयः धार्तराष्ट्रारणे हन्यो तन्मे क्षेमतरं भवे। संजय उवाच एव मुक्त्वा अर्जुनः शङ्खे रथोपास्थ उपाविश विसृज्य ससरं चापम् शोक संविघ्न मानसः। ओम तत्सदिति श्रीमद् भगवद गीतासु उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोध्यायः अथ द्वितीयोध्यायः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् प्रसीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवान् उवाच कुतस्त्वाकस्मलमिदं विस्मे समुपस्थितम् अनार्यजुष्टम् आश्वर्यम् अकीर्तिकरमर्जुन क्लेव्यं मास्मिकमहापार्थ नेतत्त्वयुपपद्यते क्षुद्रं हृदय दौर्बल्य त्यक्तोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्मम् अहं शङ्खे द्रोणं च मधुसूदन यशुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन। गुरुणः त्वा हि महानुभावा श्रेयो भोक्तुं भेक्षमे प्रियलोके हत्वार्थकामास्तु गुरो नैव गुञ्जीय भोगान् हृदय प्रदिग्धा न चेतन्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयो। याने विहत्वा न जिषे मम एव स्थिता प्रमुखे धार्तराष्ट्रा कार्पण्य दोषोपहत स्वभावः। पृच्छामि त्वां धर्म सम्मूढचेता यत्रेयः स्यान्निशितं ब्रूहि तन्मे शिष्यस्तेऽहं साधि मां त्वां प्रपन्नम् न हि प्रपश्यामि मम पापनोद्यां यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपद्मृद्ध राज्यं सुराणाम् अपि साधिपत्या। संजय उवाच एव मुक्त्वा ऋषिकेश गुडाकेशः परन्तपः नयोत्स इति गोविन्दम् उक्त्वा तोष्णीं बभूवः। तमुवाच ऋषिकेश प्रसन्नव भारत सेनयोरुभयोर्मध्ये निषीदन्तमिदं वचः
श्री भगवान उवाच शोचानन्व शोचस्तम् प्रज्ञावादां च भाषसे गतासु न गतासुंश्च नानुशोचन्ति पण्डिता न त्वेवाहं जातु नासम् न त्वं ने मे जनाधिपा न चैव न भविष्यामः सर्वे वयम् अतः परा देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरे प्राप्ति धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदा आगमापायिनो नित्या तान्तितिक्षस्व भारत यं हि नाव्यथयन्ते ते पुरुषं पुरुषर्षभ समदुःख सुखं धीरः सोमृतत्वाय कल्पते नास्ततो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः तनयोस्तत्त्वदर्शिभिः अविनाशी तु तन्विद्धि येन सर्वम् इदं तत् विनाशम् अव्ययस्यास्य न कश्चिन् कर्तुमर्हति अन्तवन्त इमे देह नित्यशोक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत येनं वेति हन्तारं यश्चेनं मन्यते हतम् अभवतो न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्या शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं येनम् अजमव्यय कथं सा पुरुषः पार्थ कं घातयति हन्तिका वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरो पराणि तथा शरीराणि विहाय जीर्णा न्यन्यानि संयाति नवानि देहे नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयं मदायोऽयं अक्लेद्यो शोष एव च नित्या सर्वगतः स्थाणु अचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयम् उच्यते तस्मादेवं प्रदत्तेन नानुशोचितुम् अर्हसि अथ चैनं नित्यजातम् नित्यं वा मन्यसे मृतम्
तथापि त्वं महाबाहो नयनं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्मे मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनितनान्येव तत्र का परिदेवना। आश्चर्यवत् पश्यति कश्चिदेनो तथैव चान्यः। आश्चर्यवच्चैनमन्याशृणोति श्रुत्वा फेनं वेद न चैव कश्चि। देहि नित्यम् अवध्योऽयम् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुम् अर्हसि। स्वधर्मम् अपि चावेक्ष नाविकम्पितुम् अर्हसि। धर्म्यादियुद्धाश्रेयो न्यक्षत्रियस्य न वेद्यते यदृच्छया चोपपन्नम् स्वर्गद्वारम् अपावृत। सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृश। अथ चेत्त्वम् इमं धर्म्यम् सङ्ग्रामं न करिष्यसि तथा स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्यया। संभावितस्य च कीर्तिर्मरणादतिरिच्यते भयाघृणादुपरतम् मन्सन्ते त्वां महारथा। येषां च त्वं बहुमतो भूत्वा याशसि लाघव। अवाच्यवादां च बहु वदिष्यन्ति तव हिता। निन्दन्तस्तव सामर्थ्यम् ततो दुःखतरं नुके। हतो वा प्राप्स्यसि स्वर्गम् जित्वा वा भोक्ष्यसे महि। तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। सुखदुःखे समे कृत्वा लाभालाभो जय जय। ततो युद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि। एषा ते भीता साङ्ख्ये बुद्धिर्योगे तु मां तृणु। बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहाससि। नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते। स्वल्पमप्यस्य धर्मस्य त्रायते महतो भया। व्यवसायात्मिका बुद्धि एके है कुरुनन्दन। बहुशाखायनन्ताश्च बुद्धयो व्यवसायिना। यामि मां पुष्पितां वाचं प्रवदन्त्य विपश्चितः। वेदवादे रतः पार्थ नान्यदस्तीति वादिनः।
कामात्मानः स्वर्ग परा जन्म कर्म फल प्रदा क्रिया विशेष बहुला भोगेश्वर्य गतिं प्रति भोगेश्वर्य प्रसक्तानां तया पैहृत चेतसा व्यवसायात्मिका बुद्धि समाधाना विधीयते त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वंद्वो नित्य सत्त्वस्थो निर्योग क्षेमे आत्मवान् यावानर्थ उदपाने सर्वतः संप्रतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते संगोस्तु कर्मणि योगस्था कुरु कर्माणि संगम त्यक्त्वा धनंजय सिद्ध सिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण वरं कर्म बुद्धि योगा धनंजय बुद्धो शरणं अन्विच्य त्रिपणाः फलहेतवः बुद्धियुक्तो जहाति है उभे सुकृते दुष्कृते तस्मान् योगाय युज्यस्व योगा कर्म सुकौशला कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्म बंध विनिर्मुक्ता पदम गच्छन्ति नामया यदा ते मोह कलिलां बुद्धिर्व्यतीतरिष्यति तदा गन्तासि निर्वेदा श्रोतव्यस्य श्रुतस्य च श्रुति विप्रतिपन्नाते यदा स्थास्यति निश्चला समाधावचला बुद्धि तदा योगम् अवाप्स्यसि अर्जुन उवाच स्थित प्रज्ञस्य का भासा समाधिस्थस्य केशव स्थित धि किं प्रभासेत किमासीत ब्रजेत के श्री भगवान वाच प्रजहाति यदा कामा सर्वान् पार्थ मनोगता आत्मन्येवात्मना तुष्टः स्थित प्रज्ञस्तदोचते दुखे सुनिन्दिन मना सुखेषु विगतस्पृहा वीतराग भय क्रोधा स्थित धीर्मुनिरुच्यते या सर्वत्रानभिस्नेह तत्तत्प्राप्य शुभाशुभ नाभिनन्दति नाद्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संघर्ते चाया कूर्मोङ्गानि विसर्वशः इन्द्रियाणि इन्द्रियार्थेभ्य तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते
यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगस्ते सूपजायते संगात संजायते कामः कामात् क्रोधो विजायते क्रोधान् भवति सम्मोहा सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशान् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषविमुक्तेस्तु विषयानिन्द्रियश्चर आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्न चेतसो ह्याशु बुद्धि पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावेतः शान्ति अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरताम् यन्मनो नो विधीयते तदस्य हरति प्रज्ञा वायुर्नाभिमिवांसि तस्मान्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्य तस्य प्रज्ञा प्रतिष्ठिता यानि सर्वभूतानां तस्यां जागर्ति संयमे यस्यां जागर्ति भूतानि सा निशा पश्यतो मुने आपूर्यमाणम् अचल प्रतिष्ठां समुद्रमापः प्रविशन्ति तन्वत्कामा यं प्रविशन्ति सर्वे शशान्तिमाप्नोति न कामकामी विहाय कामान् यः सर्वान् पुमान् चरति निःस्पृहा निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा श्यामन्तकालेऽपि ब्रह्मनिर्वाणं पृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः अथ तृतीयोऽध्यायः अर्जुन उवाच जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिस्त्रेणेव वाक्येन बुद्धिं मोहयसि मे तदेकं वद निश्चेत्य येन श्रेयोऽहमाप्नुयाम् श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा
पुरा प्रोक्ता मया नघ ज्ञान योगेन सांख्यानां कर्म योगेन योगिनां न कर्मणा मनारंभा नैष्कर्म्यं पुरुषोष्णुते न चासन्न्यसनादेव सिद्धिं समधिगच्छति नहि कश्चित् क्षणमपि जातदिष्टस्य कर्म कृते कार्यते अवसः कर्म सर्वः प्रकृति जैर्गुण कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरं इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते यस्तिन्द्रियाणि मनसा नियम्या रभते अर्जुन कर्मेन्द्रिय कर्मयोगं असक्तः स विशेषते नियतं कुरु कर्म त्वं कर्म जायो ह्य कर्मणः शरीर यात्रा पिचते न प्रसिद्धेत कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसवेष्यध्वम् एष वोत्तिष्ठ कामधो देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परम् अवाप्सथ इष्टान् भोगानि भो देवा दास्यन्ते यज्ञभाविता तैर्दत्तानप्रदायेभ्यो यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिष भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणा अन्नान् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञाद् भवति पर्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भव तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं मानुवर्तयति यः अघायुरिन्द्रिया रामो मोघं पार्थ सजीवति यस्त्वात्मरतिरेप्स्या आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्ट तस्य कार्यं न वेद्यते नैव तस्य कृतेनार्थो न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थः व्यपाश्रयः तस्मादसक्ता सततम् कार्यं कर्म समाचर असक्तो याचरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धे आस्थिता जनकादयः लोकसङ्ग्रहमेवापि
संपर्शन कर्तुम अर्हसि। यद्यदाचरति श्रेष्ठ तत्तदेवेतरो जनः सजत् प्रमाणं कुरुते लोकस्तदनु वर्तते। न मे पार्थास्ति कर्तव्यं त्रिश्लोकेषु कश्चन त्रिश्लोकेषु किञ्चन नानवाप्तम् अवाप्तव्यम् वर्त एव च कर्मणि। नह्यहम् यदि ह्यहम् न वर्तेयम् जातु कर्मण्यतन्द्रितः मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशः। उत्सीदेयुर्मे लोका न कुर्याम् कर्म छेदः। शङ्करस्य च कर्ता स्याम् उपहन्याम्यमा प्रजा। सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वान् तथा सक्त। चिकीर्षुर्लोके संग्रह न बुद्धिभेदं जनये अज्ञानं कर्म संगिनां। जोषयेत् सर्व कर्माणि विद्वान् युक्तः समाचर। प्रकृतेः क्रियमाणानि गुणे कर्माणि सर्वशः। अहंकार विमूढात्मा कर्ताहमिति मन्यते। तत्त्ववित्तो महाबाहो गुणकर्म विभागयो गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते। प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु। तान् कृत्स्नविदो मन्दान् कृत्स्नभिन्ना विचालये। मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मे चेतसा। निराशीर्निर्ममो भूत्वा युध्यस्व विगते ज्वरः। ये मे मतं इदं नित्यम् अनुतिष्ठन्ति मानवा। श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः। ये त्वेतदव्य सूयन्तो नानुतिष्ठन्ति मे मता। सर्वज्ञान विमूढास्तान् विद्धि नष्टान चेतसः। सदृशं चेष्टते स्वस्य प्रकृतेर्ज्ञानवानपि। प्रकृतिं यान्ति भूतानि निग्रहा किं करिष्यति। इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितः तयोर्नमसमागच्छेत् तो यस्य परिपन्थिनः। श्रेयान् स्वधर्मो विगुणः परधर्मात्सुनुष्ठितः। स्वधर्मेन दिनं श्रेयः परधर्मो भयावहः। अर्जुन उवाच अथ केन प्रयुक्तोऽयम् पापं चरति पुरुषः। अनिच्छिन्नपि वार्ष्णेय बलादिव नियोजितः। श्रीभगवान् उवाच काम एष क्रोध एष रजोगुणः समुद्भवः।
महाशनो महापापमा विध्येनम इह वैरिणम धूमे नावृते वयने यथा दर्शो मलेन च यथुल्बेनावृतो गर्भ तथा तेनेदम आवृता आवृतम ज्ञानमेतेन ज्ञानिनो नित्यवैरिणाम् कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धि अस्याधिष्ठानम् उच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनाम् तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहेन ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहु इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर् बुद्धेः परतस्तु सः एवं बुद्धे परं बुद्ध्वा सन्तम्भ्यात्मानमात्मना जय शत्रुं महाबाहो कामरूपं दुरासद ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः अथ चतुर्थोऽध्यायः इमं विवस्व श्रीभगवानुवाच इमं विवस्वते योगः प्रोक्तवान् अहमव्यय विवस्वान् मनवे प्राह मनुरुक्षा कवे ब्रवी एवं परंपरा प्राप्त इमं राजर्षयो विदुः सकाले नेह माता योगो नष्टा परंतप अर्जुन सैवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं एतदुत्तम अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतन्विजानीया त्वमादौ प्रोक्तवानिति श्रीभगवान् उवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि स प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं त्रजाम्यः परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यां एवं यो वेति तत्त्वतः
त्यक्त्वा देहं पुनर्जन्म नेति मामेति सोऽर्जुन। वीतराग भय क्रोधा मन्मया मामुपाश्रिता बहवो ज्ञान तपसा पूता मन भावमागता ये यथा माम प्रपद्यन्ते तां तथैव भजाम्यह। मम वर्तमान वर्तन्ते मनुष्याः पार्थ सर्वशः कांक्षन्तः कर्मणां सिद्धे यजन्त एह देवता क्षिप्रम् हि मानुषे लोके सिद्धिर्भवति कर्मजा। चातुर्वर्ण्यं मया सृष्टम् गुणकर्म विभागशः तस्य कर्तारमपि माम् विद्यकर्तारम् अव्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्मे फले स्पृहा इति मां यो विजानाति कर्मभिर्न सबध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुवे कुरु कर्मे तस्मात्त्वं पूर्वे पूर्वतरं कृतं किं कर्म किं अकर्मेति कवयोऽप्यत्र मोहिता तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षशेषु वा कर्मणो ह्यपि बोधव्यम् बोधव्यं चापि कर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः। कर्मण्यकर्म यः पश्ये अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्नकर्मकृ यस्य सर्वे समारंभा काम संकल्प वर्जिता ज्ञानांगि दग्ध कर्मण तमाहो पंडितं बुधा। त्यक्त्वा कर्म फलासंगं नित्य तृप्तो निराश्रयः कर्मण्यभि प्रवृत्तोऽपि नैव किञ्चिन् करोति सः। निराशीर्यत चित्तात्मा त्यक्त सर्व परिग्रह शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषा यदृच्छा लाभ संतुष्टो द्वन्द्वातीतो विमत्सरः समासिद्धावसिद्धौ च कृत्वापि न निबध्यते। गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते। ब्रह्मार्पणं ब्रह्महवीर ब्रह्माग्नो ब्रह्मणाहुतं ब्रह्मवेतेन गन्तव्यं ब्रह्मकर्मे समाधिना देवमेवापरियज्ञं योगिनः पर्युपासते। ब्रह्माग्नावपरियज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनेन्द्रियाण्यन्ये संयमाग्निसजुह्वति शब्दादीन् विषयानन्ये इन्द्रियाग्निसजुह्वति
सर्वाणीन्द्रिय कर्माणि प्राण कर्माणि चापरे आत्मसंयम योगाग्नो जोहवती ज्ञान दीपिते द्रव्ययज्ञास्तपोयज्ञ योगयज्ञास्तथा परे स्वाध्याय ज्ञान यज्ञाश्च यतया संसित व्रता अपाने जोहवती प्राणा प्राणे पानम तथा परे प्राणापान गति रुद्वा प्राणायाम परायणा अपरे नियताहारा प्राणान प्राणेश्व जोहवति सर्वे पेते यज्ञ विदो यज्ञ क्षपित कल्मषा यज्ञ शिष्टामृत भुजो यान्ति ब्रह्म सनातनम् नायम लोकोऽस्ति यज्ञस्य कुतोऽन्या कुरु सत्तम एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्म जान विदितान सर्वान् एवं ज्ञात्वा विमोक्षसे श्रेयान् द्रव्यमयान् यज्ञान् ज्ञान यज्ञा परंतप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तन्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषाणि द्रक्षस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेन वृजनं संतरिष्यसि यथेधांसि समिन्दोऽग्ने भस्मसात् कुरुते अर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रम् इह वेद्यते तत्स्वयं योग संसिद्ध कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचरेणादि गच्छति अज्ञश्च श्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तः कर्मणां ज्ञानसञ्चिन्नः संशय आत्मवन्तं न कर्माणि निमदनन्ति धनञ्जय तस्मादज्ञानसम्भूतम् हृतिस्थं ज्ञानासिनात्मनः चित्तेनं संशयं योगाम् आतिष्ठो तिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यास योगो नाम चतुर्थोऽध्यायः अथ पञ्चमोऽध्यायः।
अर्जुन वाच संन्यासं कर्मणां कृष्ण पुनर्योगं च संससि यच्छ्रेय एतयोरेकां तन्मे ब्रूहि सुनिश्चितां। श्री भगवान वाच संन्यासः कर्मयोगश्च निःश्रेयस करावभा तजोस्तु कर्म संन्यास कर्मयोगो विशिष्यते। ज्ञेयः सनित्य संन्यासी यो न द्वेष्टि न कांक्षति निर्द्वंद्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोग पृथंग बाला प्रवदंती न पंडिता एकमभ्यासितः सम्यक् उभयोर्विन्दते फलम्। यत्सांख्ये प्राप्यते स्थानम् तन्योगैरपि गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्तुम् अयोग्यतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चिन् करोमीति युक्तो मन्येत तत्त्ववेन् पश्यन् शृण्वन् स्पृशन् जिग्रह अस्नन् गच्छन् स्वपन् स्वसा प्रलिपन् विसृजन् गृह्णन् उन्मिशन् निमिशन्नपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारय ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा आत्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकी अयुक्तः कामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन्न कार्य न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभो न कर्म फल संयोगम् स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापम् न चैव सुकृतं विभो अज्ञानेनामृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु ततं ज्ञानम् येषां नाशितमात्मनः येषाम् आदित्यवज्ञानम् प्रकाशयति तत्परा तन्बुद्धयस्तदात्मानम् तन्निष्ठास्तत्परायणा गच्छन्ति पुनरावृत्ते ज्ञाननिर्धूते कल्मषा।
विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनी सुनिचे वे सुपाके चा पंडिता समदर्शिना तर्जिता सर्गो ये साम साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिता न प्रहृष्येत् प्रियं प्राप्य नोदजेत् प्राप्य च प्रिया स्थिर बुद्धिरसं मूढो ब्रह्मवेन् ब्रह्मणि स्थितः बाह्यस्पर्शे सुसक्तात्मा विन्दत्यात्मनि यत्सुखा सब्रह्म योगे योक्तात्मा सुखम अक्षयम अश्नुते ये हि संस्पर्श जा भोगा दुख यो नएवते आद्यन्तवन्तः कौन्तेय न ते सूरमते बुधा शक्नोति है व्यासोडो प्राग शरीर विमोक्षणा काम क्रोधो धवम वेगम सयुक्ता सा सुखी नरः योन्तः सुखोन्तराराम तथान्तर ज्योतिरेव्यः सयोगी ब्रह्म निर्वाण ब्रह्म भूतोदि गच्छति लभन्ते ब्रह्म निर्वाण ऋषिया क्षीण कल्मषा छिन्न द्वेधा यतात्मानः सर्वभूतहिते रता काम क्रोध विमुक्तानां यतीनां यतचेतसां अभितो ब्रह्म निर्वाण वर्तते विदितात्मना स्पर्शान् कृत्वा बहिर्बाह्या चक्षुश्चैवान्तरे भ्रुवो प्राणापान समो कृत्वा नासाभ्यन्तरचारिणो यतेन्द्रिय मनो बुद्धि मुनिर्मोक्ष परायण विगते छा भय क्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञ तपसां सर्वलोके महेश्वरा सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं ऋच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः अथ षष्ठोऽध्यायः श्रीभगवानुवाच अनाश्रितः कर्मफलम् कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासम् इति प्राहुः योगं तं विद्धि पाण्डव न ह्यसन्न्यस्त संकल्पो योगी भवति कश्चन आरुरुक्षोर्मुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव समः कारणम् उच्यते यदा हिनेन्द्रियार्थेषु न कर्मस्वनुसज्जते
सर्व संकल्प सन्यासी योगारूढ़स्तदोचते उद्धरेदात्मनात्मानं नात्मानं अवसादये आत्मैव ह्यात्मनो बंधु आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयो ज्ञान विज्ञान तृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्ट्रास्मे कांचनः सुहृन्मित्रार्युदासीन मध्यस्थ द्वेषे बंधुषु साधुस्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीते सततम् आत्मानं रहसि स्थितः एकाकी यदि चित्तात्मा निराशीरपरग्रह शुचो देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नातिश्रितं नातिनीचं चैलाजनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्या योगम् आत्मविशुद्धये समं काय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्षनासिकाग्रं स्वं दिशश्चानवलोकया प्रशान्तात्मा विगतभिः ब्रह्मचारे मृते स्थितः मनः संयम्यमच्चित्तो युक्त आसीत् मत्परः युञ्जन्नेवं सदात्मानं योगी नियते मानसः शान्तिं निर्वाणपरमां मत्संस्थां मधिगच्छति न तस्नतस्तु योगोऽस्ति न चैकान्तं मनस्नतः न चाति स्वप्नशीलस्य जाग्रतो नैवेचार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहा सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परम ते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखम् आत्यन्तिकं यत् बुद्धिग्राह्यं मतीन्द्रियं वेत्ति यत्र न चैवायम् स्थितश्चलति तत्त्वतः
यम लब्ध्वा च परम लाभम मन्यते नाधिकं तदा यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःख संयोग वियोगं योग संगिता सनिश्चयेन योक्तव्यो योगो निर्विण्ण चेतसा संकल्प प्रभवान कामां त्यक्त्वा सर्वान शेषतः मनसैवेन्द्रिय ग्रामं विनियम्य समन्ततः शनै शनै रूपरमे बुद्ध्या धृति गृहीतया आत्मसंतं मनः कृत्वा न किञ्चिन्नपि चिन्तये यतो यतो निश्चलति मनस्सञ्चलमस्थिरम् ततस्ततो नियम्येतन् आत्मन्येव वशं नये प्रशान्ते मनसं येन योगिनं सुखमुत्तमम् उपैति शान्तरजसम् ब्रह्मभूतम् अकल्मषम् युञ्जन्नेवं सदात्मानं योगी विगते कल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि इच्छते योग युक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं चामयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं येन मां सर्वभूतस्थितं यो मां भजत्येकत्वम् आस्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मोपम येन सर्वत्र समं पश्यति योऽर्जुन सुखं वाहि दिवा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिरा चञ्चलं हि मनः कृष्ण प्रमाथि बलभद्रिण तस्याहं निग्रहं मन्ये वायोर्वेष दुष्कर श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगी दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुम् उपायतः अर्जुन उवाच अयति श्रद्धयोपेतो योगाचलितमानसः अप्राप्य योग संसिद्धे काम गतिं कृष्ण गच्छति कच्चिन्नो भय विभ्रष्ट छिन्ना भ्रम इव नश्यति अप्रतिष्ठो महाबाहो विमूढ़ो ब्रह्मणा पथि
एतन्मे संदेहं कृष्ण क्षेत्रमर्हस्य शेषतः तदन्यः संशयस्यास्य क्षेता न ह्युपपद्यते। श्री भगवान उवाच पार्थनेवेह नामोत्र विनाशस्तस्य वेद्यते नहि कल्याण कृत कश्चिन् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् प्रसिद्ध्वा शाश्वती समा शुचीनां श्रीमतां गेः योगे भ्रष्टो भी जायते अथवा योगिनामेव कुले भवति धीमता एतन्हि दुर्लभतरम् लोके जन्म दीदृश तत्र तं बुद्धि संयोगं लभते पौर्वदेहिकम् यदते चा ततो भूयः संसिद्धो कुरु नन्दन पूर्वाभ्यासेन तेन ह्रियते यवसोऽपि सा जिज्ञासुरपि योगस्य शब्दब्रह्मादि वर्तते प्रयत्नात् यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्ध ततो याति परां गते तपस्विभ्योऽधिको योगी ज्ञानेभ्योऽपि मदोऽधिकः कर्मेभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां मन्गतेनान्तरात्मनां श्रद्धावान् भजते यो मां समयुक्त तमो मतः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयम योगो नाम षष्ठोऽध्यायः। एक तिहाई पाठ हो गया है और 40% कुल श्लोक जो गीता के हैं उनमें 40% पाठ हो चुका है। हरि बोल। अथ सप्तोऽध्यायः। श्री भगवान उवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं यथा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं सविज्ञानं इदं वक्ष्याम्यशेषतः यज्ज्ञात्वा नेह भूयोऽन्यं ज्ञातव्यम् अवशिष्यते मनुष्याणां सहस्रेषु कश्चिन्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेति तत्त्वतः भूमिरापो न लो वायुः खं मनो बुद्धिरेव च अहंकार इतीयं मे भिन्ना प्रकृतिरष्टधा अपरेयं यतस्त्वन्यां
प्रकृतिं विद्धि मे पराम्। जीव भूतां महाबाहो ययेदं धार्यते जगः एतन् योनीनि भूतानि सर्वाणि त्युपधारय। अहं कृत्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यं किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो प्रणवः सर्ववेदेषु शम्दःखे पौरुषं नृषो पुण्यो गन्धा पृथिव्यां च तेजश्चास्मि विभावस जीवनं सर्वभूतेषु तपश्चास्मि तपस्सु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनां बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामः बलं बलवतां चाहं कामरागविवर्जिता धर्मा विरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये च सात्विका भावा राजसास्तामसाशये मते वेति तान् वेद्ये न त्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावे येभि सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमं व्ययम्। देवी हे सा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमा। मायया प्रहृतज्ञाना आसुरं भावमाश्रिता चतुर्विधा भजन्ते मां जनाः सुकृतनोऽर्जुन। आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्त एक भक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थः अहं स च मम प्रियः उदाराः सर्व एव ते ज्ञानी त्वात्मैव मे मता आस्थितः सहयुक्तात्मा मामेवानुत्तमां गते। बहूनां जन्मनाम् अन्ते ज्ञानवान् मां प्रपद्यते। वासुदेवः सर्वम् इति समहात्मा सुदुर्लभा कामेस्तैस्तैर्हृतज्ञाना प्रपद्यन्ते न देवता। तं तं नियमम् आस्थाय प्रकृत्या नियता स्वया यो यो यां यां तनुं भक्ता श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यः। सतया श्रद्धया युक्ता तस्याराधनमीहते लभते च ततः कामा
मय विहिता नितां अंतवत्तु फलं तेषां तन्भवत्यल्पे मेधसां देवान् देवी अजो यान्ति मन्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्ना मन्यन्ते माम बुद्धया परं भावं अजानन्तो ममाव्ययं मनुत्तमं नाहं प्रकाशा सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्यय वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां तन्दगतं पापं धनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रता जरामरणमोक्षाय मामाश्रित्य तन्ति ये ते ब्रह्म तन्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिल साधिभूतादिदेवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः अथाष्टमोऽध्यायः अर्जुन उवाच किं तन्ब्रह्म किमध्यात्मा किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथम् ज्ञेयोऽसि नियतात्मभिः श्रीभगवान् उवाच अक्षरं ब्रह्म परम स्वभावो ध्यात्ममुच्यते भूतभावोद्भव करो विसर्गः कर्मसंहितः अधिभूतं चरो भावा पुरुषश्चाधिदैवता अधियज्ञो हमेवात्र देहे देहे वृतांबर अन्तकाले च मामेव स्मरन्मुक्त्वा कलेवरा यः प्रयाति समन्भाव याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरा तं तमेवैति कौन्तेय सदा तन्भावो भावितः तस्मात् सर्वेषु कालेषु मामनुस्मर्युध्य च मय्यर्पिते मनोबुद्धिः मामेवेश्चंश संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना
परमं पुरुषं दिव्य ज्ञाति पार्थानुचिन्तया कविं पुराणं अनुशासितारं अलोरणीयांसं मनुस्मरेद् यः सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णं तमसा परस्ता प्रयाण काले मनसा चलेन भक्त्या युक्तो योग बलेन चैव ब्रुवोर्मध्ये प्राणमावेश सम्यक् सतम परम पुरुषमुपैति दिव्या यदक्षरं वेद विदो वदन्ति विशन्ति अन्यतयो हितरागा यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्षे सर्वद्वाराणि संयम्य मनोहृदि निरोध्य च मूर्ध्याधाय आत्मनः प्राणम् आथितो योग धारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मर यः प्रयाति तजं देह स याति परमां गते अनन्न चेता सततम् यो मां स्मरति नित्यशः तस्याहं सुलभा पार्थ नित्ययुक्तस्य योगिनः मामुपेते पुनर्जन्म दुःखालयं शाश्वता नाप्नुवन्ति महात्मानः संसिन्धिं परमां गता आ ब्रह्म भुवनान् लोका पुनरावर्तिनोर्जुन मामुपेति तु कौन्तेय पुनर्जन्मे न वेद्यते सहस्रयुगपर्यन्तम् अहर्यन् ब्रह्मणो विदुः रात्रिं युगे सहस्रान्तम् तेहो रात्रिविदो जना अव्यक्तान् व्यक्तयः सर्वा प्रभवन्त्यः रागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामः स एवायम् भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यः रागमे परस्तस्मात्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यत्सु नाविनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहु परमां गते यं प्राप्य न निवर्तन्ते तन्धामे परमं मम पुरुषः स परः पार्थ भक्त्या लभ्य स्तनन्यया यस्यान्तास्थानि भूतानि येन सर्वं इदं तत यत्र काले त्वनावृत्ते आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायण तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्म विदो जना।
धूमो रात्रे तथा कृष्ण षण्मासा दक्षिणायन तत्र चांद्रमसं ज्योति योगी प्राप्य निवर्तते शुक्ल कृष्ण गति येते जगतः शाश्वते मते एक आयात्य नावृत्ते अन्यया वर्तते पुनः नैते श्रुति पार्थ जान योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योग्ययुक्तो भवार्जुन वेदेषु यज्ञेषु तपासु चैव दानेषु यत्पुण्यफलं प्रतिष्ठा अत्येति तत्सर्वमिदं विदित्वा योगी परम स्थानमुपैति चाद्या ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर ब्रह्म योगो नाम अष्टमोध्यायः अथ नवमोध्यायः श्री भगवान उवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ज्ञात्वा मोक्षसे शुभा राजविद्या राजगुह्यं पवित्रं इदमुत्तमं प्रत्यक्षावगमं धर्म्यः सुसुकं कर्तुमव्ययम् अश्रद्धधाना पुरुषा धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्यु संसार है वर्तमनि मया तदम इदं सर्वं जगदव्यक्तय मूर्तिना मत्स्थानी सर्वभूतानी न चाहम ते स्वस्थितः न च मत्स्थानी भूतानी पश्चिमे योगमेश्वरं भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यम् वायु सर्वत्र गोमहा तथा सर्वाणि भूतानि मत्स्थानि त्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिका कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यह प्रकृतिं स्वामवष्टव्य विस्तृजामि पुनः पुनः भूतग्रामं इमं कृत्नं अवशं प्रकृतेर्वशा न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृति श्रूयते सचराचर हेतुनानेन कौन्तेय जगद्वि परिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रिता परं भावम् अजानन्तो मम भूत महेश्वरा मोघासा मोघ कर्माणो मोघ ज्ञाना विचेतसा राक्षसीं आसुरीं चैव प्रकृतिं मोहिनीं त्रिता
महात्मानस्तु मां पार्थ देवीं प्रकृतिम आश्रिता भजन्ति नन्न मनसो ज्ञात्वा भूतादिम व्यय सततम् कीर्तयन्तो मां यतन्तश्च दृढव्रता नमश्चन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्रतो मुख अहम क्रतुरहम यज्ञ सुधाहम अहमोषध मंत्रोहम अहमेवाज्यम अहम अग्निरहम होता पिताहमस्य जगतो माता धाता पितामह वेद्यम पवित्रमोंकार ऋक्षा में यजुरेव च गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुरे प्रभुवा प्रलया स्थान निधानं बीजमव्यय तपाम्यहम् अहम् वर्ष निग्रहणाम् युत्सजामि च अमृतम् चैव मृत्योश्च सतसच्चाहम् अर्जुन वैविद्या मां सोम पापोत पापा यज्ञरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोका अश्नन्ति दिव्यां दिविदेव भोगां ते तं भुक्त्वा स्वर्गलोकं विशालम् क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्म मनो प्रपन्ना गतागतं काम कामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियोक्तानां योगक्षेमं वहाम्यह येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विता तेऽपि मामेव कौन्तेय यजन्त विधिपूर्वका अहं सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेन तश्च वन्ति ते यान्ति देवव्रता देवा पितृन् यान्ति पितृव्रता भूतानि यान्ति भूतेज्या यान्ति मन्याजिनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति ततहं भक्तिप्रहितम् अस्नामि प्रेतात्मनः यत्करोषि यदस्नासि यज्जोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणा शुभाशुभय फलैरेव मोक्ष से कर्म बंधन संन्यास योग युक्तात्मा विमुक्तो मामुपैशसि समोहम सर्वभूतेषु न मे देशोऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यः अपि चेत्सु दुराचारो भजते मामनन्यभा
साधु रे समन्तव्य सम्यं व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा सस्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्ता प्रणश्यति माम हि पार्थ व्यपाश्रित्य ये पिशु पाप योनयः स्त्रियो वैश्या तथा शूद्र ते पियान्ति परां गते किं पुनर्ब्राह्मणा पुण्य भक्ता राजर्षयस्तथा अनित्यं सुखं लोकं इमं प्राप्य भजस्व मां मन्मना भव मन भक्तो मन्या जी माम नमस्कुरो मामे वैशसि युक्त्वैवं आत्मानं मत्परायणः ओम तत्सदिति श्रीमद् भगवद गीतासु उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्णार्जुन संवादे राज विद्या राज गुह्य योगो नाम नवमोध्यायः। हरे कृष्णा। तो अध्याय की संख्या के अनुसार हमने 50% पाठ किया है, लेकिन श्लोकों की संख्या के अनुसार 53% पाठ किया है। हरि बोल। तो अब शाम को हम शुरू करेंगे 7:15। हाँ, 7 बजे का समय है, तो 7:15 बज जाएगा। आप लोग 7 से पहले आ जाएं, जो उत्साही हैं तो वे जो है समय से पहले आते हैं। ठीक है, बहुत बहुत धन्यवाद। हमारा जो गीता पाठ आज का हुआ है, इसलिए हुआ है कि संकीर्तन आंदोलन संपूर्ण पृथ्वी के जितने नगर गांव हैं उनमें फैले और प्रभुपाद की पुस्तकों का जो है बड़े धमाके धार जो है वितरण हो। श्रील प्रभुपाद की। हाँ, कुछ बोलेंगे ये। हाँ, सदानंद बलदेव प्रभु।